व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया। उक्तं च वाक्यपदीये यावत् सिद्धम् असिद्धं वा साध्यत्वेन अभिधीयते आश्रितक्रमरूपत्वात् सा क्रियेत्यभिधीयते। व्यापारः क्रिया भवति। कीदृशी क्रिया? साध्यत्वेन अभिधीयमाना क्रिया। साध्यत्वेन अभिधीयमाना नाम साध्यम् इति प्रतीतेः विषयः। साध्यं नाम साधयामि इति कश्चित् चिन्तयति तर्हि किमपि करणीयमस्ति। एवं तादृशरीत्या करणीयं कृतं नास्ति, करणीयमस्ति, तदेव साध्यं भवति। एवञ्च क्रिया सर्वत्रापि साध्यम् इति रीत्या प्रतीयते। इदानीं पाकः करणीयः तर्हि अवश्यं वयं जानीमः तत्र कर्म करणीयमस्ति। कीदृशं कर्म? एकस्य अधिश्रयणम्, एकस्य पात्रस्य अधिश्रयणं, चुल्युपरि अधिश्रयणं करणीयं। तस्मिन् पात्रे स्थाली नाम पात्रमस्ति इति चिन्तयन्तु। स्थाल्यां तण्डुलस्य निक्षेपः करणीयः, जलमपि योजनीयं। पाकः भवति वा न वा इति। अन्ते पात्रस्य अधश्रयणं कर्तव्यम्। एवं पचति इति वदामः तर्हि वयम् अवश्यं जानीमः तत्र एतत् सर्वं साधनीयमस्ति। एवञ्च क्रिया इत्युक्ते क्रिया साधनीया भवति। क्रियायाः अपरं नाम व्यापारः। तद्वत् भावना इति अभिधा अपि अस्ति, भावना इति नाम अपि अस्ति व्यापारस्य। अत एव भावनाभिधा मीमांसकाः व्यापारः इत्यस्य स्थाने भावनाशब्दस्य प्रयोगं कुर्वन्ति। अतः उक्तं भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया। तत्र प्रमाण उच्यते यावत् सिद्धम् असिद्धं वा साध्यत्वेन अभिधीयते। सिद्धम् असिद्धं वा यावत् साध्यत्वेन अभिधीयते। अत्र सिद्धम् इत्यस्य निष्पन्नम् इत्यर्थः। अत्र असिद्धं नाम सिद्धं नास्ति, परन्तु पश्चात् करणीयमस्ति। करणीयं यत् कृतं तर्हि तद् सिद्धं, भूतकाले वर्तमानं, भूतकालावच्छिन्नं सिद्धम्। अपाक्षीत् इति अपचत् इति च सिद्धं भवति। असिद्धम् इदानीं वर्तमानम् अपि असिद्धं भवति। भविष्यत्काले करिष्यमाणमपि असिद्धं भवति। एवञ्च क्रिया तर्हि अथवा व्यापारः तर्हि व्यापारः पूर्वं जातः सिद्धः, परन्तु इदानीं क्रियते अथवा भाविकाले करिष्यते, तर्हि व्यापारः असिद्धः। एवञ्च भूतकालावच्छिन्नं सिद्धं, वर्तमानकालावच्छिन्नं वा भविष्यत्कालावच्छिन्नं वा असिद्धम्। एतत् सर्वं साध्यत्वेन अभिधीयते। साध्यत्वेन अभिधीयते नाम साध्यमिति उच्यते। एवं क्रिया अस्ति तर्हि
क्रिया साध्या भवति। अर्थात् पूर्वं जातं तर्हि तस्मिन् काले क्रिया साध्या आसीत्, एवञ्च सा क्रिया साधिता। अतः क्रिया साध्या एव भवति। पुनः भविष्यत्काले तर्हि साध्या भवति। एवञ्च यत् साध्यत्वेन साध्यमिति प्रतीयते तादृशी क्रिया इति प्रतिपादनस्य नामकरणस्य साङ्गत्यं किम्? आश्रितक्रमरूपत्वात् सा क्रियेत्यवधीयते। आश्रितः क्रमः यस्य तादृशं रूपम् आश्रितक्रमरूपम् अस्ति क्रियायाः। क्रमरूपं नाम प्रथमं किमपि करणीयं, ततः परं किमपि करणीयम्, एवं कश्चन क्रमः अस्ति। क्रमेण क्रियते, क्रमेण निष्पाद्यते, साध्यते। अतः क्रमेण साध्यते क्रियते इत्यतः क्रिया इति अभिधीयते, क्रिया इति उच्यते। एवञ्च भूतकाले वा भवतु, वर्तमानकाले वा भवतु, भविष्यत्काले वा भवतु, तत्र यः व्यापारः अस्ति स व्यापारः केनापि क्रमेण करणीयः एव, साध्यः एव। एवञ्च साध्यत्वेन तत्र प्रतीतिः अस्ति क्रियायाः। तत्र मानमस्ति वा प्रमाणमस्ति वा? केचित् वदिष्यन्ति न च साध्यत्वेन अभिधाने मानाभावः। साध्यत्वेन अभिधाने मानाभावः इति न च वाच्यं। साध्यत्वेन अभिधाने मानं नास्ति इति पूर्वपक्षः अस्ति, तर्हि एवं न वक्तव्यं। न च साध्यत्वेन अभिधीयमाने मानाभावः। पचति, पाकः, करोति, कृतिरित्यादौ धात्वर्थावगम अविशेषेऽपि क्रियान्तराकाङ्क्षा अनाकाङ्क्षयोर्दर्शनस्यैव मानत्वात्। पचति पाकः, करोति कृतिः इत्यादौ धात्वर्थावगम अविशेषेऽपि क्रियान्तराकाङ्क्षा अनाकाङ्क्षयोर्दर्शनस्यैव मानत्वात्। किं पचति इत्यत्र यः धात्वर्थः स एव धात्वर्थः पाकः इत्यत्रापि। करोति इत्यत्र यः धात्वर्थः व्यापारः स एव धात्वर्थः व्यापारः कृतिः इत्यत्रापि। परन्तु पचति इत्युक्ते क्रियान्तरस्य आकाङ्क्षा न भवति। पचति इत्यत्र आकाङ्क्षा नास्ति, पाकः इत्यत्र आकाङ्क्षा अस्ति। पाकः तत्र पाकः किं? पाकः भवति वा, पाकः अभवत् वा, पाकः भविष्यति वा इति तत्र सन्देहः, आकाङ्क्षा अस्ति। एवञ्च पचति इत्यत्र क्रियान्तराकाङ्क्षा नास्ति, क्रियान्तरम् अस्तु इति चिन्ता नास्ति। परन्तु पाकः इत्यत्र क्रियान्तरं किम्, अपरा क्रिया अवश्यं स्यात्। तत्र कृतिः इत्यत्रापि कृतिः इत्युक्ते कृतिः तदनन्तरं किं, कृतिः इत्यनेन कस्याः क्रियायाः सम्बन्धः इति आकाङ्क्षा अस्ति। एवञ्च यदि आकाङ्क्षा क्रियान्तरस्य अपरस्याः क्रियायाः आकाङ्क्षा न भवति तर्हि तत्र साध्यत्वेन प्रतीतिः।
यदि क्रियान्तरस्य आकाङ्क्षा अस्ति पाकः इत्यादौ तर्हि तत्र साध्यत्वेन प्रतीतिः नास्ति। अतः उच्यते क्रियान्तराकाङ्क्षा अनुत्थापता अवच्छेदकरूपं साध्यत्वम्। साध्यत्वं नाम क्रियान्तरस्य आकाङ्क्षायाः अनुत्थापकत्वं। पचति इत्युक्ते क्रियान्तरस्य आकाङ्क्षां न उत्थापयति। अतः तत्र क्रियान्तराकाङ्क्षायाः अनुत्थापकता एव पचति इत्यस्य। एवञ्च क्रियान्तराकाङ्क्षा अनुत्थापकता अवच्छेदकत्वं साध्यत्वम्। अर्थात् क्रियान्तरस्य आकाङ्क्षां न जनयति न उत्थापयति तर्हि साध्यं भवति। एवञ्च तादृश क्रियान्तराकाङ्क्षा अनुत्थापकता अवच्छेदकरूपवत्वं तद्रूपत्वम् असत्त्वभूतत्वम्। तत्र असत्त्वभूतं नामानि सत्त्वभूतानि, क्रिया असत्त्वभूता। एवञ्च असत्त्वभूतं नाम सत्त्वं नाम द्रव्यसदृशमिदस्ति। द्रव्यं सत्त्वं भवति, परन्तु द्रव्यवत् नास्ति क्रिया, तर्हि असत्त्वरूपः भावः भवति। एवञ्च तिङ्पदे तिङन्तपदे यः व्यापारः अस्ति सः व्यापारः असत्त्वभूतः। अर्थात् असत्त्वभूतत्वं नाम क्रियान्तराकाङ्क्षा अनुत्थापकता अवच्छेदकत्वम्। एवञ्च क्रियान्तराकाङ्क्षायाः तत्र उत्थानं नास्ति। एवमेव तत्र तिङ्पदैः अभिधीयमाना क्रिया साध्या भवति, परन्तु सुबन्तपदेन। पाकः इति सुबन्तपदम्। एवञ्च पचुधातोः निष्पन्नः। तत्र पचुधातोः घनिति कृत्प्रत्ययः आगतः अस्ति। तद्वत् कृतिः इत्यत्र कृधातोः कृतिन् इति कृत्प्रत्ययः अस्ति। तत्र उभयत्रापि साध्या क्रिया न, परन्तु सत्त्वभूतः भावः तत्र। परन्तु पचति इत्यत्र असत्त्वभूतः भावः साध्यत्वेन प्रतीयमानः। पुनः पश्चात् वदिष्यति आचार्यः, सर्वत्रापि धातुवाच्या क्रिया असत्त्वभूता। पाकः इत्यत्रापि पचु धातुना उच्यमाना क्रिया साध्या भवति, परन्तु तत्र कृत्प्रत्ययः आगतः इति कारणेन कृत्प्रत्ययेन पाकः इत्यत्र कृत्प्रत्ययः घन्य तेन उच्यमाना क्रिया सत्त्वभूता भवति। एवञ्च तत्र द्रव्यमिव। अत एव तत्र लिङ्गसङ्ख्याद्यन्वयः। पाकः इत्यत्र पुंलिङ्गस्य, पुनः पाकः इत्यत्र एकवचनस्य च अन्वयः। तद्वत् कृतिः इत्यत्र स्त्रीलिङ्गस्य सङ्ख्यायाश्च अन्वयः।
पचति इत्यत्र अपि लिङ्गान्वयः नास्ति चेदपि संख्या अस्ति, परन्तु संख्या तु तिङर्थे कर्तरि वा कर्मणि वा अन्वयति। पश्चात् तत् सर्वं स्पष्टं भविष्यति। एवं वाक्यपदीयं वदति यावत् सिद्धं, तत्र सिद्धमसिद्धम् इत्यत्र सिद्धं भूतकालावच्छिन्नम्, असिद्धं वर्तमानकालावच्छिन्नं भविष्यत्कालावच्छिन्नं वा, एवञ्च तिङन्तविषये उच्यते। तत्र सर्वमपि क्रियाजातं साध्यत्वेन अभिधीयते। तत्र क्रमः अस्ति, क्रमेण क्रियते। क्रमेण क्रियते इत्यस्य एवम् आशयः नास्ति सर्वत्रापि कश्चन निश्चितक्रमः अस्ति न, परन्तु क्रमः अस्ति। सर्वमपि एकवारं युगपत् सर्वमपि न भवति, सर्वमपि न साध्यते, परन्तु क्रमेण साध्यते। अर्थात् पचधातोः वयं वदामः पाकः इति वदामः, तर्हि पाकः सम्पद्यते कथं? पाचकः आगत्य, पाचकः कर्ता अस्ति, सः आगत्य सः चुल्युपरि पात्रं निदधाति, ततः पात्रे जलं क्षिपति, तण्डुलं क्षिपति, अधस्तात् सन्धापनं करोति, पुनः पाकस्य निरीक्षणं करोति मध्ये मध्ये, पुलागानाम् उद्धृत्य पुनः अन्ते पाकः विक्लित्तिविशेषः सञ्जातः इति ज्ञाते सति पात्रस्य अधः स्थापनमपि करोति। एवञ्च क्रमः तत्र अस्ति। तादृशक्रमेण क्रियमाणत्वात् क्रिया इति अभिधा भवति इति तत्र उक्तं। पुनः तिङ् पदैः अभिधीयमाना क्रिया, तिङन्त पदे विद्यमानेन धातुना अभिधीयमाना क्रिया असत्त्वभूतः भावः। एवञ्च तत्र लिङ्गान्वयः नास्ति, तत्र क्रियायां संख्यान्वयः नास्ति, एवञ्च असत्त्वभूतः भावः, एवञ्च साध्यत्वेनैव प्रतीतिः इति वाक्यपदीयम्। असत्त्वभूतो भावश्च तिङ्पदैरभिधीयते इति वाक्यपदीयकारिका भागः। तदनन्तरं तद्विषये स्पष्टतया प्रतिपादनं पचधातोः व्यापारस्य विषये। अयं व्यापारः भूत्कारत्व अधःसन्धापनत्वादि तत्तद्रूपेण वाच्यः। व्यापारः कः अस्ति? व्यापारः पचति इत्यत्र व्यापारः कः अस्ति इति प्रश्ने सति वर्णयति। फुत्कारः अग्नेः ज्वालनाय फुत्कारं करोति, वायुं बहिर्निष्क्रामयति, एवञ्च वायुना अग्निः प्रेरितः ज्वलति, एवञ्च फुत्कारः अस्ति। एवञ्च फुत्कारेण अग्निः ज्वलति, अग्निना अधः पात्रस्य अधः सन्तापनं क्रियते, एवञ्च स्वयमेव फुत्कारः न भवति। एवञ्च यः पाचकः अस्ति तत्र तस्य चेतनांशेन प्रेरणा भवति। एवञ्च चेतनावत्सु कश्चन व्यापारः अस्ति। एवञ्च सः व्यापारः यत्न इत्युच्यते।
तादृशयत्नेन प्रेरितः वायुः बहिरागत्य अग्निं प्रेरयति। अग्नेः ज्वाला अस्ति, तेन रससन्तापनं भवति। एवञ्च तत्र पचति इत्यत्र कः व्यापारः? फूत्कारत्वम्, अधःसन्तापनत्वं, यत्नत्वम् इत्यादि वक्तव्यं। तत्तद्रूपेण वाच्यः नाम तत्र व्यापारः फूत्कारः, अधःसन्तापनम्, एवञ्च पाचकनिष्ठयत्नः। एवं किं कारणं? एतादृश तत्तत्प्रकारः बोधस्य अनुभवसिद्धत्वात्। पचति इत्युक्ते एवञ्च फूत्कारत्व, अधःसन्तापनत्व, यत्नत्वादिरूपेण तादृशप्रकारेण बोधः भवति। एवञ्च पाकः एका क्रिया, पाकव्यापारः एका क्रिया अस्ति, परन्तु तत्र एतेषां क्रमेण बोधः भवति। अस्माकं पचति इत्युक्ते बोधः भवति। तदानीं सन्देहः, पचति इत्युक्ते यदि फूत्करोति, पाचकः फूत्करोति, पुनः सन्तापयति, अधःसन्तापनं करोति, तस्य यत्नः अस्ति। चुल्युपरि स्थालीं क्षिपति, स्थापयति, तदनन्तरं चुल्लेः पात्रस्य अधःकरणमपि, अधः स्थापनमपि अस्ति। एवं विविधानां व्यापाराणां प्रतीतिः पचति इत्यत्र भवति। तर्हि पचतादोः नानार्थत्वं भवति वा न वा? एवञ्च नानार्थकः धातुः इति प्रतीतिः भवति वा? न च नानार्थतापत्तिः। एवञ्च नानार्थतापत्तिः नानार्थत्वं न आपद्येत इति निरासः क्रियते। न च नानार्थतापत्तिः इति वचनेन। एवञ्च पचधातुः अधःसन्तापनादि फूत्कारादिरूपेण प्रतीतिं जनयति इति कारणेन नानार्थकः इति चिन्ता मास्तु। तदादिन्यायेन बुद्धिविशेषादेः शक्यतावच्छेदकानाम् अनुगमकस्य सत्त्वात्। तत्र एवं विविधबुद्धेः, फूत्कारः इति बुद्धिः, अधःसन्तापनमिति बुद्धिः, एतादृश ज्ञानम् अस्माकं विभिन्नज्ञानं भवति चेदपि एतत् सर्वम् एकं। अत्र सर्वत्रापि एकः व्यापारः, एवञ्च फलकजनकविक्लित्तिजनकः एक एव व्यापारः इति बुद्धिविशेषः, ज्ञानविशेषः अस्माकमस्ति। तेन ज्ञानविशेषेण किं भवति इत्युक्ते एतेषां सर्वेषाम् अपि अल्पाल्पव्यापाराणां, लघुव्यापाराणाम्, अवयवभूतव्यापाराणां समूहभूतः एकः व्यापारः विक्लित्तिजनकः इति बोधविशेषः अस्माकं भवति। एवञ्च एते व्यापारविशेषाः सर्वे मिलित्वा
एकः व्यापारः पाकव्यापारः भवति इति एकत्वबोधजनकः बुद्धिविशेषः अस्माकमस्ति। एवञ्च स एव तत्र बुद्धिविशेषः एकत्वस्य क्रियाणाम् एकत्वस्य गमकः भवति। तत्र उदाहरणं भवति तदादिन्यायेन बुद्धिविशेषादेः शक्यतावच्छेदकानाम् अनुगमकस्य सत्त्वात्। अनुगमकं किम् अस्ति? अनुगमकमस्ति बुद्धिविशेषः। तत्र उदाहरणं तच्छब्दः अस्ति। तच्छब्दः इदानीं सः इति वयं वदामः। सः इति उक्ते सति क्वचित् घटः इति बोधः भवति, क्वचित् पटः इति बोधः भवति। परन्तु सः इत्यस्य घटः इति अर्थः पटः इति अर्थः इति कृत्वा सः इति अनेकार्थः शब्दः इति न केनापि उच्यते। किं कारणं? तत्र अनुगमकबुद्धिविशेषः। अनुगमकबुद्धिविशेषः इत्युक्ते एकस्मिन्नेव वस्तुनि प्रकरणे एकस्मिन्नेव वस्तुनि एतस्य बोधं प्रापयति तादृशबुद्धिविशेषः। एवञ्च एकस्य एव वस्तुनः ज्ञानं जनयति। तत्र रामः सीतया वनं गतवान्। रामः सीतया वनं गतवान्। तदनन्तरं वयं तत्र प्रकरणे कानिचन वाक्यानि सन्ति। पुनः तत्र सः रावणं हतवान्। सः रावणं हतवान्। तत्र स इत्युक्ते वयम् अवश्यं जानीमः तत्र सः इत्यस्य रामः इत्यर्थः। रामः इत्यर्थः। कथं? रामः इति सः इत्यस्य अर्थः नास्ति, परन्तु तच्छब्देन रामः परामृष्टः इति वयं जानीमः। यतः तत्र प्रकरणेन निष्पन्नः बुद्धिविशेषः अस्ति। तादृशबुद्धिविशेषः तच्छब्दं रामम् अनुगमयति। एवं यथा तत्र तच्छब्दादि सर्वनाम्नः प्रयोगे अर्थविशेषम् अनुगमयति तदादिशब्दः, तत्र तस्यैव बोधः भवति। तत्र नानार्थत्वं न स्वीक्रियते सर्वनाम्नां। तद्वदत्र यद्यपि पचति इत्युक्ते विभिन्नव्यापाराणां बोधः भवति चेदपि बुद्धिविशेषः एतत् सर्वम् एकस्याः क्रियायाः अवयवभूतं भवति इति बुद्धिविशेषः अस्माकमस्ति। तादृशबुद्धिविशेषः अनुगमकः भवति। अतः नानार्थत्वम् अननुगत नानाधर्माविच्छिन्न एवञ्च अननुगत नानाधर्माविच्छिन्न शक्तिविशेषः यत्र अस्ति तत्रैव नानार्थत्वम्। अनुगतः अनुगमकेन बोधितः तर्हि तत्र नानार्थत्वं नास्ति।
एव आख्याते क्रियैकत्वव्यवस्थावि अवच्छेदकबुद्धिविशेषैक्यम् आदायैव एवञ्च बुद्धिविशेषाणाम् अवच्छेदकबुद्धिविशेषः अस्ति एवञ्च तादृशबुद्धिविशेषस्य ऐक्यं स्वीकृत्यैव तत्र क्रियायाः एकत्वव्यवहारः पचति इत्यत्र एकक्रिया इति व्यवहारः एवं भवति। उक्तञ्च वाक्यपदीये गुणभूतैरवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते। वाक्यपदीये एवं भवति। गुणभूतैः अवयवैः एवञ्च गुणभूताः अवयवाः भवन्ति तत्र केषां समूहः भवति इत्युक्ते क्रमजन्मनां व्यापाराणां क्रमेण जायमानाः व्यापाराः सन्ति। ते व्यापाराः गुणभूताः अवयवाः एवञ्च पाकव्यापारः इति मुख्यव्यापारः तस्य गुणभूतः भवति भूत्कारः अधसन्तापनं यत्नः इत्यादयः व्यापाराः अवयवभूताः गुणाः मुख्यस्य व्यापारस्य एवञ्च तेषां क्रमजन्मनां क्रमेण जायमानानां व्यापाराणां बुद्ध्या प्रकल्पिता भेदः बुद्ध्या अभेदं प्रकल्प्य क्रिया इति व्यपदिश्यते। क्रिया इति व्यपदिश्यते। क्रिया इति व्यपदेशः भवति। व्यपदेशो नाम विशिष्टव्यवहारः। एवञ्च पाक इति विशिष्टव्यवहारः अस्ति। एवञ्च पाक इति विशिष्टव्यापारे नानाव्यापाराः भवन्ति। क्रमेण जायमानाः नानाव्यापाराः, परन्तु ते व्यापाराः सर्वे एकमेव अर्थं साधयन्ति इति कृत्वा अस्माकं बुद्धिविशेषः एकः अस्ति। तादृशबुद्धिविशेषः तेषां व्यापाराणाम् अभेदं कल्पयन्ति। अतः वयमपि जानीमः एका क्रिया पचति इत्यत्र एका क्रिया एवञ्च बुद्धिविशेषः तत्र अनुगमकः अस्ति इति ज्ञातव्यम्। धात्वर्थं निरूप्य तिङर्थमाह आश्रयेत्युति फलाश्रये व्यापाराश्रये चेत्यर्थः। फलाश्रयः कर्म ओदनं पचति इत्यत्र पचति इत्यत्र तिङ् प्रत्ययः अस्ति। ति प्रत्ययः तत्र ओदनं पचति इति वयं वदामः। तत्र पचधातोः अर्थः अस्ति। पचधातोः अर्थः व्यापारः अपि अस्ति, फलमपि अस्ति। फलस्य आश्रयः भवति। फलं कुत्र अस्ति? फलं विक्लित्तिः भवति। विक्लित्तिः ओदनं पचति इत्यत्र ओदने अस्ति। देवदत्तः पचति इति वयं वदामः तर्हि पचति इत्यत्र तिङ् प्रत्ययस्य अर्थः कर्ता भवति, व्यापाराश्रयः भवति। ओदनः पच्यते इति वयं वदामः तर्हि तत्र ते इत्यस्य अर्थः भवति आश्रयः। सः आश्रयः फलस्य आश्रयः। अतः
कर्म भवति। एवञ्च फलाश्रयः कर्म व्यापाराश्रयः कर्ता। एवं तर्हि फलाश्रयः कर्म इति वयं वदामः, व्यापाराश्रयः कर्ता इति वयं वदामः। तत्र फलाश्रयः इति उच्यमाने फलमपि तिङर्थः भवति वा न वा? तद्वत् व्यापाराश्रयः कर्ता इति उच्यमाने व्यापारः अपि तिङर्थः भवति वा? नैव। कस्मात्? फलं धातोः अर्थः, व्यापारः धातोः अर्थः इति उक्तम्। अतः यदि धातोः अर्थः फलं भवति, धातोः अर्थः व्यापारः भवति, तर्हि अन्येन अर्थात् धातुना लेभ्यः भवति व्यापारः, धातुना लेभ्यं भवति फलम्। अनन्यलेभ्यः शब्दार्थः। एकस्य शब्दस्य प्रयोगे सति तेनैव शब्देन लेभ्यः अर्थः, तर्हि तस्य शब्दस्य अर्थः। अन्येन शब्दांशेन, अन्येन शब्देन प्राप्यते तर्हि तस्य अर्थः नास्ति। इदानीं धातोः अर्थः फलमित्युक्तं, धातोः अर्थः व्यापारः इत्युक्तं। पुनः तिङर्थः व्यापाराश्रयः भवति इत्युक्तं, तिङर्थः फलाश्रयः भवति। क्वचित् फलाश्रयः, क्वचित् व्यापाराश्रयः। तत्र व्यापाराश्रयः इति यद्यपि वयं वदामः, तत्र व्यापारांशः धातोः अर्थः। फलाश्रयः इति वयं वदामः तर्हि फलं धातोः, फलांशः धातोः अर्थः। अतः केवलम् आश्रयः इत्येव अर्थः तिङ् प्रत्ययस्य अस्ति। एवञ्च तद् अन्यथा अपि वयं ज्ञातुं शक्नुमः। शक्यतावच्छेदकं च आश्रयत्वं। शक्यतावच्छेदकं किमस्ति? आश्रयत्वमेव, न तु फलाश्रयत्वं व्यापाराश्रयत्वं वा। शक्यतावच्छेदकं तत्र तिङ् प्रत्ययस्य अथवा अन्यस्य प्रत्ययस्य, तर्हि तिङ् प्रत्ययः अस्ति तर्हि कर्मप्रत्ययः भवति, तर्हि कर्मप्रत्ययस्य शक्यतावच्छेदकं किं? केवलम् आश्रयत्वं। पचति इत्यत्र कर्तृप्रत्ययः, तत्रापि शक्यतावच्छेदकं केवलम् आश्रयत्वं। कस्य आश्रयः इति विचारे सति अत्र कर्तृप्रत्ययसंव्यवहारः, तर्हि व्यापाराश्रयः, कर्मप्रत्ययसंव्यवहारः, तर्हि फलाश्रयः इति ज्ञानं भवति। पुनः एतादृश आश्रयत्वं वस्तुतः तत्तच्छक्तिविशेषरूपम् इति सुबर्थनिर्णयप्रकरणमस्ति, अत्र अस्ति। तस्मिन् प्रकरणे वक्ष्यते शक्तिः, शक्तिविशेषं तत्तच्छक्तिविशेषरूपम्। एवञ्च तादृश आधारत्वेन, व्यापारस्य आधारत्वेन भवितुं या शक्तिः अस्ति, आधारः भवितुं या शक्तिरस्ति, सा शक्तिरेव वस्तुतः तत्र शक्यतावच्छेदकम् आश्रयत्वम्। तद्वत् फलस्य आश्रयः भवितुं या शक्तिरस्ति, सा शक्तिरेव तत्र
ശക്യതാവച്ഛേദകം ആശ്രയത്വം. ഏതാദൃശവ്യാഖ്യാനസ്യ കിം പ്രയോജനമിതി വയം സുബർത്ഥനിർണയേ പഠിഷ്യാമः.